नमस्काराः सुहृदः सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे भवतां समेषां स्वागतम् अस्ति। विगते सप्तविंशत्यधिकशततमे पाठे अवधातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि। ततः अग्रे अद्य अष्टाविंशत्यधिकशततमे पाठे केचन धातवः उच्यन्ते, तेषां रूपाणि यथासाध्यं निगद्यन्ते। तत्र प्रथमो धातुः वर्तते धाबु गतिशुद्ध्योः। गतौ अर्थे शुद्धौ च अर्थे अयम् उदित धाव धातुः अस्ति। उदित्वस्य फलम् इड् विकल्पः, उदितो वा इति जानन्ति। अयं धातुः स्वरितेत वर्तते। लिखितं स्वरितेत अर्थात धावु इत्यत्र यः उकारः सः स्वरितः अस्ति। तस्य इत्वात् अयं धातुः स्वरितेत भवति। तस्य फलं भवति उभयपदम्। परस्मैपदी अपि अस्ति, आत्मनेपदी अपि अस्ति। कर्तृगामिनि क्रियाफले आत्मनेपदम्, अन्यत्र परस्मैपदम्। स्वरितहितः कर्तृभिप्राये क्रियाफले इति सूत्रेण। अतः धावधातोः रूपाणि परस्मैपदे प्रथमम् उच्यन्ते, तदनन्तरम् आत्मनेपदे वक्ष्यन्ते। परस्मैपदे लटि धावति धावतः धावन्ति, धावसि धावतः धावतः, धावामि धावावः धावामः। गतौ अर्थे अस्य धातोः प्रयोगः नितरां प्रसिद्धः। धावनं भवति अतिशयेन, तीव्रेण वेगेन गमनं चलनं धावनं। धावन प्रतियोगिता आयोज्यन्ते, प्रतियोगितासु धावकाः धावन्ति। भिन्न भिन्न मीटर इत्यादि भी मापितानां स्थानानां धावन प्रतियोगिता भवति। 100 मीटर प्रतियोगिता, 200 मीटर प्रतियोगिता, 400 मीटर प्रतियोगिता, 1 किलोमीटर धावन प्रतियोगिता एवमेव बहवः प्रतियोगिताः भवन्ति। धावने अर्थे अयं धातुः नितरां सुप्रसिद्धः। शुद्धिः अपि अर्थः वर्तते अस्य धातोः। तत्र प्रयोगं जानन्ति। शुद्धौ अर्थे वस्त्र प्रक्षालनं यद् भवति तद् भवति वस्त्रधावनं। वासांसि धावति, प्रक्षालयति, शोधयति, निर्मलीकरोति इत्यर्थः। लटि रूपाणि उक्तानि। लिटि दधाव दधावतुः दधावुः, दधाविथ दधावथुः दधाव, दधाव दधाविव दधाविम। लुटि धाविता धावितारौ धावितारः, धावितासि धावितास्तः धावितास्तः, धावितास्मि धावितास्वः धावितास्मः। दृटि धाविष्यति धाविष्यतः धाविष्यन्ति, धाविष्यसि धाविष्यथः धाविष्यथ, धाविष्यामि धाविष्यावः धाविष्यामः। लोटि धावतु धावतात् धावतां धावन्तु, धाव धावतात् धावतं धावत, धावानि धावाव धावाम। लङि अधावत अधावताम अधावन, अधावः अधावतम अधावत,
अधावम अधावाव अधावाम। विधिलिंगी धावेत धावेताम धावेयुः धावेः धावेतम धावेत धावेयम धावेव धावेम। आशीर्लिंगी धाव्यात् धाव्यास्ताम धाव्यासु धाव्याः धाव्यास्तम धाव्यास्त धाव्यासम धाव्यास्व धाव्यास्म। लुंगी अधावीत अधाविष्टाम अधाविषु अधावीः अधाविष्टम अधाविष्ट अधाविषम अधाविश्व अधाविष्म। एवं परस्मैपदे रूपाणि उक्तानि तथैव आत्मनेपदी अपि भवन्ति। आत्मनेपदे रूपाणि लटि धावते धावेते धावन्ते धावसे धावेते धावद्वे धावे धावावहे धावामहे। लिटि दधावे दधावाते दधाविरे दधाविषे दधावाथे दधाविद्वे दधाविड्वे। इन वर्तते वकार तस्मात् परः इट् तस्मात् परस्य षेध्वं लुङ्लिटां धस्य मूर्धन्यो भवति विकल्पेन विभाषेटः इति सूत्रेण। इणः षेध्वं लुङ्लिटां धोङ्गात् इति नित्यं प्राप्तम् इदागमं बाधित्वा इणः परो य इट् तस्मात् परेषां षेध्वं लुङ्लिटां धस्य मूर्धन्यो भवति विकल्पेन विभाषेटः इति सूत्रेण। अत्र इण अस्ति वकारः तस्मात् परः यः लिटः ध्वमः धकारः तस्य विकल्पेन धत्वे रूपद्वयं भवति। दधाविड्वे दधाविद्वे दधावे दधाविवहे दधाविवहे। लुटि धाविता धावितारौ धावितारः धावितासे धावितासाथे धाविताद्वे धाविताहे धावितास्वहे धावितास्महे। लिटि धाविष्यते धाविष्येते धाविष्यन्ते धाविष्यसे धाविष्येते धाविष्यद्वे धाविष्ये धाविष्यावहे धाविष्यामहे। लोटि धावताम धावेताम धावन्ताम धावस्व धावेताम धावध्वम धावै धावावहै धावामहे। लंगी अधावत अधावेताम अधावन्त अधावथा अधावेताम अधावध्वम अधावे अधावावहि अधावामहि। विधिलिंगी धावेत धावेयाताम धावेरन धावेथा धावेयाताम धावेध्वम धावेय धावेवहि धावेमहि। आशीर्लिंगी धाविशिष्ट धाविशीयास्ताम धाविशीरन धाविशिष्ठाः धाविशीयास्ताम धाविशीध्वम धाविशीध्वम धाविशीय धाविशीवहि धाविशीमहि। लुंगी अधाविष्ट अधाविषाताम अधाविषत अधाविष्ठाः अधाविषाताम अधाविध्वम अधाविध्वम अधाविषि अधाविष्महि अधाविष्महि। लिंगी अधाविष्यत अधाविष्येताम अधाविष्यन्त अधाविष्यथा अधाविष्येताम अधाविष्यध्वम अधाविष्ये अधाविष्यावहि अधाविष्यामहि। एवं अस्य धातोः उभयोरपि पदयोः सर्वाणि रूपाणि निगदितानि। दधाव दधावे इति लिटि रूपे उक्ते। अग्रे अथोष्मान्ता आत्मनेपदिनः। अग्रे धातवः सन्ति ते आत्मनेपदिनः सन्ति अनुदात्तेतः सन्ति। ऊष्मान्ताः सन्ति शलः ऊष्माणः सः तालव्य षकारान्ताः मूर्धन्य षकारान्ताः दन्त्य सकारान्ताः हकारान्ताश्च धातवः सन्ति ऊष्मान्ताः। तत्र प्रथमं धातुरस्ति धुक्ष धिक्ष संदीपन क्लेशन जीवनेषु। संदीपने अर्थे क्लेशने अर्थे जीवने च अर्थे हेतौ द्वौ धातु स्तः आत्मने पदिनः सन्ति। अतः धुक्ष धातोः रूपाणि लटि धुक्षते लिटि दुधुक्षे लुटि धुक्षिता लिटि धुक्षिष्यते लोटि धुक्षताम लंगी अधुक्षता विधिलिंगी धुक्षेत आशीर्लिंगी धुक्षिशिष्ट लुंगी अधुक्षिष्ट लिंगी अधुक्षिष्यत। तथैव धिक्ष धातोः
लटी दीक्षते लिटि दिधिक्षे लुटि दीक्षिता लिटि दीक्षिष्यते लोटि दीक्षताम लंगी अधिक्षत विधिलिंगी दीक्षेत आशीर्लिंगी दीक्षिशिष्ट लुंगी अधिक्षिष्ट लिंगी अधिक्षिष्यत। उक्तम रूपम धुक्षते दुधुक्षे दीक्षते दिधिक्षे। एक एकम रूपम लटी लिटि च द्वयोः धातुओः उक्तमस्ति। अग्रे धातुरस्ति वृक्ष वर्णे। वृक्ष धातुः अस्ति। तरुपर्यायः यः वृक्ष शब्दः स प्रातिपदिक संज्ञकः। अयं धातुरस्ति वृक्ष इति षकारान्त अन्त्यस्तु अकारः इति संज्ञकः अस्ति लुप्यते धातुः वर्तते षकारान्तः ऊष्मान्ताः इति उक्तम्। अस्य वृक्ष धातोः रूपाणि लटि वृक्षते लिटि ववृक्षे लुटि वृक्षिता लिटि वृक्षिष्यते लोटि वृक्षतां लङि अवृक्षत विधिलिंगी वृक्षेत आशीर्लिंगी वृक्षिशिष्ट लुङि अवृक्षिष्ट लिंगी अवृक्षिष्यत। वृक्षते अर्थात वृणोति। प्रयोगः दृश्यते क्वापि ग्रन्थाः अन्वेषणीयाः कुत्र वर्णे अर्थ अयं धातुः प्रयुक्तः इति। भागवतादिषु रूपं मृग्यं लभ्यते चेत् वक्तव्यं लब्धं। वृक्ष धातोः वर्णे अर्थे प्रयोगः अत्र ग्रन्थे लब्धः। अग्रे अस्ति शिक्ष विद्योपादाने। अयं धातुस्तु प्रयोग बहुलः। शिक्ष धातोः प्रयोगः बाहुल्येन अस्ति। शिक्षा अस्मादेव धातुः शब्दः निर्मितः शिक्षा। गुरोश्च हलः इति अप्रत्यये टापि स्त्रीत्वे शिक्षा इति भवति। शिक्षा तु सुतरां प्रसिद्धः शब्दः। शिक्षा शिक्षणं शिक्षा मंत्रालयः शिक्षा निदेशालयः शिक्षकाः ये शिक्षयन्ति ते शिक्षकाः। शिक्षिकाः स्त्रीलिंगे शिक्षणं प्रशिक्षणं बाहुल्येन प्रयोगो भवति अस्य धातुः। एतद् धातु निर्मितानां शब्दानां आत्मनेपदी धातुरस्ति अतः लटि रूपाणि भवन्ति। शिक्षते शिक्षेते शिक्षन्ते शिक्षसे शिक्षेते शिक्षध्वे शिक्षे शिक्षावहे शिक्षामहे। अभिज्ञान शाकुन्तले पद्यमस्ति यतो यतः षट् चरणो विवर्तते ततस्ततः प्रेरित वामलोचना विवर्तित भ्रू रियमद्य शिक्षते भयाद कामापि नेत्र विभ्रमम्। दुष्यन्तः शकुन्तलाम् अधिकृत्य कथयति कश्चन भ्रमरः कुतश्चित् आगत्य शकुन्तलायाः मुखं परिचुम्बितुम् इच्छति तदा सा भयात् यदा नेत्र विभ्रमं करोति भ्रू विभ्रमं करोति तदा वर्णयति अकामा अपि भयात् इयं शकुन्तला नेत्र विभ्रमं शिक्षते। ट्रेनिंग गृह्णाति नेत्र विभ्रमस्य शिक्षते प्रशिक्षणं गृह्णाति इत्यर्थः। लटि रूपाणि उक्तानि लिटि शिशिक्षे शिशिक्षाते शिशिक्षिरे शिशिक्षिषे शिशिक्षाते शिशिक्षिध्वे शिशिक्षे शिशिक्षिवहे शिशिक्षिमहे लुटि शिक्षिता शिक्षितारौ शिक्षितारः शिक्षितासे शिक्षितासाते शिक्षिताध्वे शिक्षिताहे शिक्षितास्महे शिक्षितास्महे लिटि शिक्षिष्यते शिक्षिष्येते शिक्षिष्यन्ते
शिक्षिष्यसे शिक्षिष्येते शिक्षिष्यद्वे शिक्षिष्ये शिक्षिष्यावहे शिक्षिष्यामहे। लोटी शिक्षताम शिक्षेताम शिक्षन्ताम शिक्षस्व शिक्षेताम शिक्षध्वम शिक्षै शिक्षावहै शिक्षामहै। लङि अशिक्षत अशिक्षेताम अशिक्षन्त अशिक्षथा अशिक्षेताम अशिक्षध्वम अशिक्षे अशिक्षावहै अशिक्षामहि। विधिलिंगी शिक्षेत शिक्षेयाताम शिक्षेरन शिक्षेथा शिक्षेयाताम शिक्षेध्वम शिक्षेय शिक्षेवहि शिक्षेमहि। विधिलिंगी रूपाणि युक्तानि। आशीर्लिंगी शिक्षिशिष्ट शिक्षिषीयास्ताम शिक्षिषीरन शिक्षिशिष्ठा शिक्षिषीयास्थाम शिक्षिषीध्वम शिक्षिषीय शिक्षिषीवहि शिक्षिषीमहि। लुङि अशिक्षिष्ट अशिक्षिषाताम अशिक्षिषत अशिक्षिष्ठा अशिक्षिषाताम अशिक्षिध्वम अशिक्षिषि अशिक्षिष्वहि अशिक्षिष्महि। दृङि अशिक्षिष्यत अशिक्षिष्येताम अशिक्षिष्यन्त अशिक्षिष्यथा अशिक्षिष्येताम अशिक्षिष्यध्वम अशिक्षिष्ये अशिक्षिष्यावहि अशिक्षिष्यामहि। एवं सर्वाणि रूपाणि उक्तानि। शिक्ष धातोः अनन्तरं धातुरस्ति भिक्ष भिक्षायाम् अलाभे लाभे च। केचित् वर्णयन्ति यत् अस्य धातोः त्रयः अर्थाः उक्ताः सन्ति। भिक्षायां भिक्षा इति एकः अर्थः, अलाभे लाभाभावे द्वितीयः अर्थः, लाभे इति तृतीयः अर्थः। एवमपि निरूपयन्ति यत् भिक्षा एक एव अर्थः वर्तते। भिक्षा ग्रहण काले क्वचित् भिक्षा लभ्यते क्वचित् नापि लभ्यते। दुत्कार पूर्वं निषेधन्ति। कस्मिंश्चित् गृहे गम्यते तत्र गृहस्वामिना भिक्षा दीयते, कुत्रचित् निषिध्यते। गम्यतां गम्यताम् इति अपसार्यते भिक्षुकः। भिक्षायाः लाभे अपि भिक्षायाः अलाभे अपि भिक्षाटने अर्थे अयं धातुः अस्ति। एवमपि वर्णयन्ति। जवत् अत्रैव भवतु अद्य पाठविरामः। ओम शान्तिः शान्तिः शान्तिः।